परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतांश्चराचरगणां बाह्यस्थितान् रक्षितुम् सर्वामर्त्यपलायनौषधमतिज्वालाकनं भीकरम् निक्षिप्तं गरळङ्गळे नगिलितं नोद्गीर्णमेव त्वया सकलामरातिभयदश्रेल कथं वा त्वया दृष्टदुतिं च करे हृतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धगुटिका वा कण्ठदेशे हृदः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद सकृदेव भवतः सेवानतिर्वानुति पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मादृशां स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं तर्सन्मुनिगणं नश्यत्र पञ्चं लयं पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवा योगक्षेमधुरन्धरस्य सकलश्रेयप्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्याकरव्यापिनः सर्वचिस्यदयाकरस्य भवतः किं वेदिरद्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृतापूर्णे प्रसन्ने मनः कुम्भे साम्बतवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां बुद्धिमादरेण सुमनः समुद्यन्मनो मन्थालं धृतभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कलपतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते पुण्याचलमार्गदर्शितसुधामूर्ति प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाधो निधिः प्रागल्भेन विजृम्भते सुमनसंवृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलितः काल सुखाविष्कृतः जज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते शिवानन्दलहरिपोर् यन्त्रेण वचो घटेन कविकाकुल्योपकुलयात्रमयी
वेद